व्यालम्बमानसितपट्टकगुच्छशोभिस्फूर्जन्मणिघटितहारविरोचमानम् मातर्महेशमहिले तव बाहुमूले केयूरकद्वयमिदं विनिवेशयामि विततनिजमयूखैः निर्मितामिन्द्रनीलैः विजितकमलनालालीनमत्तालिमालाम् मणिगणखचिताभ्यां कङ्कणाभ्यामुपेतां कलयवलयराजीं हस्तमूले महेशी नीलपट्टमृदुगुच्छशोभिता बद्धनैकमणिजालमञ्जुलाम् अर्पयामि वलयात् पुरःसरे विस्फुरत् कनकतैत्रपालिकाम् आलवालमिव पुष्पधन्वना बालविद्रुमलतासु निर्मितम् अङ्गुलीषु विनिधीयतां शनैः अङ्गुलीयकमिदं मदर्पितम् विजितहरमनो भूमत्तमातङ्गकुम्भस्थलविलुलितकूजत्किङ्किणीजालतुल्याम् अविरतकलनादैः ईशचेतो हरन्तीं विविधमणिनिबद्धां मेखलामर्पयामि व्यालम्बमानवरमौक्तिकगुच्छशोभि बिभ्राजिहाटकपुटद्वयरोचमानम् हेम्ना विनिर्मितमनेकमणिप्रबन्धम् नीवीनिबन्धनगुणं विनिवेदयामि विनिहितनवलाक्षा पङ्कबालातपौघे मरकतमणिराजी मञ्जुमञ्जीरघोषे अरुणमणिसमुद्यत्कान्तिधारा विचित्रः तव चरणसरोजे हंसकः प्रीतिमेतु निबद्धशितिपट्टकप्रवरगुच्छसंशोभितां कलक्वणितमञ्जुलां गिरिशचित्तसम्मोहिनीम् अमन्दमणिमण्डली विमलकान्तिकिम्मीरितां निधेहि पदपङ्कजे कनकघुङ्घुरुमम्बिके विस्फुरत्सहजरागरञ्जिते शिञ्जितेन कलितां सखीजनैः पद्मरागमणिनूपुरद्वयीम् अर्पयामि तव पादपङ्कजे पदाम्बुजमुपासितुं परिगतेन शीतांशुना कृतान्तनुपरम्परामिव दिनान्तरागारुणाम् महेशि नवयावकद्रवभरेण शोणीकृतां नमामि नखमण्डलीं चरणपङ्कजस्थां तव।